यावत् पवनो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते। यावत्पर्यन्तं वायुः शरीरे सञ्चरति तावत्पर्यन्तं बान्धवाः कुटुम्बिनश्च कुशलं वारं वारं पृच्छन्ति। यदा वायुः देहात् निस्सरति तदा भार्या अपि बिभ्यति। अतः हे मूढमते भज गोविन्दं भज गोविन्दं। सर्वेभ्यो नमो नमः। सुप्रभातं। शुभमस्तु।